हरि ओं छात्राः, इदानीं संस्कृतावधिः अस्ति। आदौ प्रार्थनां कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। भोप्रियाः छात्राः, अद्य वयं संस्कृतव्याकरणं किञ्चित् पठामः। पुनरपि सर्वेषां हार्दं स्वागतं। समासः इति व्याकरणविचारं वयं सर्वे पठामः। छात्राः, भवन्तः जानन्ति संस्कृते समासः प्रधानः अंशः अस्ति इति। तदर्थम् अहं पूर्वतनकक्षायां ये विचाराः पठिताः सन्ति तेषां किञ्चित् स्मारणं कृत्वा नूतनविचारान् अपि अहं पाठयामि। अत्र पश्यन्तु, एकं वाक्यमस्ति। अद्य रामपुत्रः श्लोकं गायति इति बहु सुलभम् एकं वाक्यमस्ति। भवन्तः पृच्छन्ति, आचार्य, रामपुत्रः इत्यस्य कः अर्थः इति। अहं वदामि, अद्य रामस्य पुत्रः श्लोकं गायति इति। तर्हि कथं रामपुत्रः रामस्य पुत्रः भवति? पश्यामः छात्राः, अत्र पश्यन्तु, रामस्य पुत्रः इत्यस्ति, विभक्तम् अस्ति, पदद्वयं विभक्तम् अस्ति। पुनः पश्यन्तु, रामस्य पुत्रः इत्यस्ति, तत्र विभक्तं वाक्यं, तस्य एव अर्थः रामपुत्रः इति पदे अस्ति। तर्हि एतादृशं पदमस्ति समस्तं पदम् इति। रामस्य पुत्रः विभक्तं वाक्यं, रामपुत्रः समस्तं पदम् इति। तर्हि विभक्तं वाक्यं वयं विग्रहवाक्यम् इति कथयामः। तर्हि समस्तं पदं किं कथयामः? समासः इति कथयामः। एवं छात्राः, विग्रहवाक्यं समासः एवं भवति। अत्र पश्यन्तु, रामस्य पुत्रः इत्यस्ति, तत्र विभागः कथं? राम इति प्रातिपदिकमस्ति, प्रातिपदिकानन्तरं सुप् इति प्रत्ययानां योजनम् अस्ति। पुनश्च पुत्र इति प्रातिपदिकं, सुप् इति प्रत्ययानां योजनम्। इदानीं सुपोधातुप्रातिपदिकयोः इति सूत्रेण अत्र सुप्रत्ययानां निष्कासनं भवति। तदा किं भवति? रामपुत्र इति प्रातिपदिकद्वयस्य योजनं भवति। छात्राः, एवं विचारं जानन्तु भवन्तः, समासः कथं भवति, विग्रहवाक्यं कथं भवति इति। पुस्तके आसीत् गतवर्षेपि। अर्थम् अनुसृत्य पदयोः अथवा पदानां संक्षेपः एव। अस्तु, इदानीं समासः इत्यस्य कः अर्थः? अर्थम् अनुसृत्य पदयोः अथवा पदानां संक्षेपः समासः। अत्र विग्रहवाक्यं पश्यन्तु, समस्तपदस्य विवरणं यद् वाक्यं करोति तद् विग्रहवाक्यम् इत्यस्ति। नाम रामपुत्रः इति समस्तपदमस्ति, तस्य विवरणं यत् वाक्यं करोति, किं वाक्यं करोति? रामस्य पुत्रः इति वाक्यं रामपुत्रः इति समस्तपदस्य विवरणं करोति। अतः एतादृशं वाक्यं भवति विग्रहवाक्यं। पश्यन्तु, अत्र इदानीम् एकत्र विग्रहवाक्यमस्ति, अन्यत्र समासः अस्ति। विग्रहवाक्ये कथं भवति? मूलरूपं सुप्रत्ययः, मूलरूपं सुप्रत्ययः इति भवति। समासे तावत् मूलरूपं सुप्रत्ययः एवं भवति। उदाहरणानि दास्यामि। सीतायाः पतिः इति विग्रहवाक्यमस्ति, तत्र समासः कथं भवेत्? सीतापतिः इति। अत्र कथं सीतायाः पतिः सीतापतिः भवति? सीतापतिः इत्यत्र मूलरूपमस्ति सीता इति। एवमेव अग्रिमम् उदाहरणं दर्शयामि। हरेः मन्दिरम् इति विग्रहवाक्यमस्ति। अत्र कथं समासः कथं भवति? हरिमन्दिरम् इति भवति। मूलरूपं किमस्ति? हरि इति, इकारान्त पुंलिङ्ग हरिशब्दः। अग्रे पश्यामः, गुरौ भक्तिः इति विग्रहवाक्यमस्ति। तर्हि समासः कथं भवेत्? गुरुभक्तिः इति। कथं? गुरु इति मूलरूपमस्ति अत्र।
अथवा प्रातिपदिकमस्ति। एवमेव अग्रिमम् उदाहरणं पश्यन्तु। नद्याः तीरम् इति विग्रहवाक्यं समासं कथं भवेत्? नदीतीरम्। नद्याः तीरम् इति विग्रहवाक्यं समासः कथं भवेत्? नदीतीरम् इति। अत्र मूलरूपं किमस्ति पश्यन्तु। अत्र मूलरूपं भवति नदी इति। एवं मूलरूपसाहाय्येन वयं समासं कर्तुं शक्नुमः। यत्र विग्रहवाक्यं भवति तत्र केवलं मूलरूपं स्वीकृत्य समासं कुर्मः इति अस्माभिः ज्ञातम्। भो प्रियाः छात्राः, इदानीं वयं समासप्रकारान् पश्यामः। यद्यपि भवन्तः ज्ञातवन्तः एव, तथापि किञ्चित् सुलभरूपेण किञ्चित् वदिष्यामि। अस्तु, इदानीं ನಾನು ಶಾಲೆಯಲ್ಲಿ ಪಾಠ ಮಾಡ್ತಾ ಇದ್ದೀನಿ ಅಂತ ಇಟ್ಕೋತೀನಿ. ನನಗೆ ಪಾಠ ಮಾಡ್ತಾ ಇರುವಂಥ ಸಂದರ್ಭದಲ್ಲಿ ಒಂದು ಪೆನ್ ಬೇಕಾಗತ್ತೆ. ಕೂಡಲೇ ನಾನು ಏನು ಹೇಳ್ತೀನಿ, ನನಗೆ ಇವಾಗ ಒಂದು ಪೆನ್ ಬೇಕಪ್ಪ ಅಂತ ಹೇಳ್ತೀನಿ. ತಕ್ಷಣ ಏನು ಮಾಡ್ತಾರೆ ಅಂದರೆ, ನನ್ನ ಕ್ಲಾಸಲ್ಲಿ ಇಬ್ಬರು ವಿದ್ಯಾರ್ಥಿಗಳಿದ್ದಾರೆ. ಒಬ್ಬನ ಹೆಸರು ರಾಮ ಅಂತ, ಇನ್ನೊಬ್ಬನ ಹೆಸರು ಸೋಮಹ ಅಂತ. ಅವರಿಬ್ಬರು ಒಳ್ಳೆ ಫ್ರೆಂಡ್ಸು. ಅವರಿಬ್ಬರು ಏನು ಮಾಡ್ತಾರೆ ಅಂದರೆ, ನನಗೆ ಪೆನ್ನನ್ನು ಕೊಡಬೇಕು ಅನ್ನುವಂಥ ಉದ್ದೇಶದಿಂದ ಅವರಿಬ್ಬರು ಓಡೋಗ್ತಾರೆ. ಓಡೋಗಿ ಬರುವಾಗ ಇಬ್ಬರೂ ಪೆನ್ನನ್ನು ಎತ್ಕೊಂಬರಲ್ಲ ಅಲ್ವಾ ಮಕ್ಕಳೇ? ಹಾಗೆ ಅದರಲ್ಲಿ ತರುವಂಥವನು ರಾಮ ಎನ್ನುವಂಥವನು ತೊಗೊಂಬರ್ತಾನೆ. ಹೋಗಿರೋದಿಬ್ಬರು ರಾಮಃ ಸೋಮಃ ಉಭವಪಿ ಗತೌ ಕಿಂತು ಆಗಮನ ಸಮಯೇ ಕೇವಲಂ ರಾಮಃ ಲೇಖನೀಂ ಆನಯತಿ. ರಾಮ ಸೋಮ ಅಂತ ಇಟ್ಕೊಂಡ್ರೆ ರಾಮ ಮೊದಲಿರುವಂಥವನು ಪೂರ್ವಪದ ಅಂತ ಇಟ್ಕೊಳ್ಳೋಣ, ಸೋಮ ಉತ್ತರ ಪದ ಅಂತ ಇಟ್ಕೊಳ್ಳೋಣ. ಹಾಗೆ ರಾಮನ್ ನಾವೇನು ಇಟ್ಕೊಳ್ಳೋಣ ಇಲ್ಲಿ ಪೂರ್ವಪದ ಅಂತ, ಪೂರ್ವಪದ ಕೆಲಸ ಮಾಡ್ತಾ ಇರುವಂಥದ್ದು. ಇನ್ನೊಂದು ಸಲ ನಾನೇನು ಹೇಳ್ತೀನಿ ಅಂದರೆ, ಮಕ್ಕಳೇ ನನಗೆ ಪುಸ್ತಕ ಬೇಕಾಗಿದೆ ತಂದು ಕೊಡ್ತೀರಾ ಅಂತ. ಮತ್ತೆ ಇಬ್ಬರೂ ಕೂಡ ನಾನು ಕುಳಿತುಕೊಳ್ಳುವಂಥ ಸ್ಥಾನದ ಕಡೆಗೆ ಓಡಿ ಹೋಗ್ತಾರೆ. ಅವರಿಬ್ಬರು ಯಾರೋ ರಾಮ ಮತ್ತು ಸೋಮ ಇಬ್ಬರು ಓಡೋಗ್ತಾರೆ. ಇವಾಗ ರಾಮ ಮತ್ತು ಸೋಮ ಇಬ್ಬರೂ ಓಡಿ ಹೋಗ್ತಾ ಇರೋದರು. ಆದರೆ ಪುಸ್ತಕವನ್ನು ತರುವಂಥವನು ಈ ಸಲ ಸೋಮ ತೊಗೊಂಬರ್ತಾನೆ. ಸೋಮ ಎನ್ನುವಂಥ ಪದ ನೋಡಿ ಮಕ್ಕಳೇ, ಅದು ಉತ್ತರ ಪದವಾಗಿದೆ. ಈಗ ನಾವೇನು ಇಟ್ಕೊಳ್ಳೋಣ, ಇದನ್ನು ಉತ್ತರ ಪದ ಅಂತ ಇಟ್ಕೊಳ್ಳೋಣ. ಅದೇ ರೀತಿಯಾಗಿ ನಾನೇನು ಹೇಳ್ತೀನಿ ಅಂದರೆ, ನಮ್ಮ ಶಾಲೆಯಲ್ಲಿರೋ ಯಾವುದೋ ಒಂದು ಮಗು, ಆ ಮಗುವಿನ ಹೆಸರು ಶ್ಯಾಮ ಅಂತ ಇಟ್ಕೊಳ್ಳೋಣ. ಆ ಮಗುವಿಗೆ ಹುಷಾರಿಲ್ಲ, ಆರೋಗ್ಯ ಚೆನ್ನಾಗಿಲ್ಲ, ಅವನ್ನು ಬೇಗ ನೀವು ಫಸ್ಟ್ ಏಡ್ ಕರ್ಕೊಂಡು ಹೋಗಿ ಅಂತ ನಾನು ಹೇಳ್ತೀನಿ. ಪ್ರಥಮ ಚಿಕಿತ್ಸಾ ಕೊಠಡಿಗೆ ಕರ್ಕೊಂಡು ಹೋಗಿ ಅಂತ ನಾನು ಹೇಳ್ತೀನಿ. ಅದೇ ರಾಮ ಮತ್ತು ಸೋಮ ಇಬ್ಬರು ಓಡೋಗ್ತಾರೆ. ಇವಾಗ ನೋಡಿ ಮಕ್ಕಳೇ, ರಾಮನಾಗಲಿ ಸೋಮನಾಗಲಿ ಅವನನ್ನು ಎತ್ಕೊಂಡು ಬರೋಕ್ಕೆ ಆಗಲ್ಲ. ಆಗ ಇಬ್ಬರೂ ಸೇರಿಕೊಂಡ್ಬಿಟ್ಟು ಅವನನ್ನು ಶ್ಯಾಮನನ್ನು ಎತ್ಕೊಂಡು ಬರ್ತಾರೆ. ರಾಮ ಸೋಮೌ ಉಭೌ ಅಪಿ ಮಿಲಿತ್ವ ಕಾರ್ಯಂ ಕುರುತಃ ಅತಃ ಉಭಯ ಪದಂ ಅಂತ ಇಟ್ಕೊಳ್ಳೋಣ. ಅಗ್ರೆ ಪಶ್ಯಂತು ಛಾತ್ರಾಃ ಪೇಟಿಕಾಯಾಃ ಅವಶ್ಯಕತಾ ಅಸ್ತಿ ಅತಃ ಅಹಂ ವದಿಷ್ಯಾಮಿ. ಪುನಃ ರಾಮ ಸೋಮೌ ಧಾವತಃ. ಅವರಿಬ್ಬರು ತುಂಬ ಕ್ಲೋಸ್ ಫ್ರೆಂಡ್ಸು, ಆಪ್ತಮಿತ್ರರು. ಓಡೋಗ್ತಾರೆ ಇಬ್ಬರು ಕೂಡ. ಆದರೆ ಇಬ್ಬರತ್ರ ತೊಗೊಂಬರೋಕ್ಕಾಗಲ್ಲ, ತುಂಬ ಭಾರವಾದಂಥ ಪೆಟ್ಟಿಗೆ ಇದೆ ಮಕ್ಕಳೇ. ಆಗೇನು ಮಾಡ್ತಾರೆ ಅಂದರೆ, ಅವರಿಬ್ಬರು ಇನ್ನೊಬ್ಬನ ಹತ್ರ ಹೇಳ್ತಾರೆ, ಅವನೇ ಭೀಮ. ಆ ಭೀಮನ ಹತ್ರ ಹೇಳಿ ಆ ಭಾರವಾದಂತಹ ಆ ಪೆಟ್ಟಿಗೆಯನ್ನು ತಂದು ಹಾಕ್ತಾರೆ. ಹಾಗಾದರೆ ರಾಮನು ಹೋಗಿದ್ದಾನೆ, ಸೋಮನು ಹೋಗಿದ್ದಾನೆ. ರಾಮನಾಗಲಿ ಸೋಮನಾಗಲಿ ಕೆಲಸವನ್ನು ಮಾಡ್ತಾ ಇಲ್ಲ, ಆದರೆ ನನ್ನ ಕೆಲಸ ಆಗಿದೆ. ಹಾಗೆ ಅಲ್ವ ಮಕ್ಕಳೇ? ಇಲ್ಲಿ ಗಮನಿಸಿ, ನಾನೇನು ಹೇಳ್ತಾ ಇದ್ದೀನಿ ಅಂದರೆ, ಇಲ್ಲಿ ಅನ್ಯ ಪದ ಅಂದರೆ ಬೇರೆ ಯಾರೋ ಒಬ್ಬನು ನೋಡಿ, ರಾಮನು ಮಾಡಿಲ್ಲ, ಸೋಮನು ಮಾಡಿಲ್ಲ, ಭೀಮ ಇಲ್ಲಿ ಕೆಲಸ ಮಾಡ್ತಾ ಇರೋದ್ರಿಂದ ಇದನ್ನು ಅನ್ಯ ಪದ ಅಂತ ನಾನು ಗುರುತಿಸ್ತೀನಿ. ಮಕ್ಕಳೇ, ಸಮಾಸ ಪ್ರಕಾರ ನೀವು ಅರ್ಥ ಮಾಡಿಕೊಂಡ್ರೆ, ಈ ಉದಾಹರಣೆಯನ್ನು ನೀವು ಅರ್ಥ ಮಾಡಿಕೊಂಡ್ರೆ ಸಮಾಸ ಪ್ರಕಾರಗಳು ತುಂಬ ಸುಲಭವಾಗಿದೆ. ನಾನಿವಾಗ ಹೇಳಿದಾಗೆ ಸಮಾಸದಲ್ಲಿ ಪದದ್ವಯಂ ಭವತಿ, ಪೂರ್ವಪದಂ ಉತ್ತರಪದಂ ಇತಿ. ಕದಾಚಿತ್ ಪಶ್ಯಂತು, ರಾಮಪುತ್ರಃ ಇತಿ ಉದಾಹರಣಂ ಅಸ್ತಿ, ತತ್ರ ಪೂರ್ವಪದಮಸ್ತಿ ಉತ್ತರಪದಂ ಕಿಮ್ ಅಸ್ತಿ. ಪುನಶ್ಚ ಕದಾಚಿತ್ ವಯಂ ಏವಂ ಪಶ್ಯಾಮಃ, ಪೂರ್ವಪದಸ್ಯ ಅರ್ಥಂ ವಯಂ ಪ್ರಧಾನರೂಪೇಣ ಸ್ಥಾಪಯಾಮಃ, ಕದಾಚಿತ್ ಉತ್ತರಪದಸ್ಯ ಅರ್ಥಂ ಪ್ರಧಾನರೂಪೇಣ ಸ್ವೀಕುರ್ಮಃ. ಪೂರ್ವ ಉತ್ತರ. ಕದಾಚಿತ್ ಉಭಯಪದಸ್ಯ ಪ್ರಾಧಾನ್ಯಂ ವಯಂ ದದ್ಮಃ, ಕದಾಚಿತ್ ಕಿಂ ಭವತಿ ಅನ್ಯಪದಸ್ಯ ಪ್ರಾಧಾನ್ಯಂ ವಯಂ ದದ್ಮಃ. ಇದಾನಿಂ ಕೃಪಯಾ ಸ್ಮರಂತು, ಪೂರ್ವ ಉತ್ತರ ಉಭಯ ಅನ್ಯ ಇತಿ ಸ್ಮರಂತು. ಇದಾನಿಂ ಛಾತ್ರಾಃ ತತ್ರ ಯೋಜಯಾಮಃ, ಪದಾರ್ಥಪ್ರಧಾನಃ ಇತಿ ಸರ್ವತ್ರ ಯೋಜಯಾಮಃ. ಪೂರ್ಣಂ ಲಕ್ಷಣಂ ಭವತಿ, ವಾಕ್ಯಂ ಭವತಿ ಪೂರ್ವಪದಾರ್ಥಪ್ರಧಾನಃ
उत्तरपदार्थप्रधानः उभयपदार्थप्रधानः पुनः अन्यपदार्थप्रधानः इति एवं लक्षणचतुष्टयम् अभवत्। तर्हि पूर्वपदार्थप्रधानः अव्ययीभावसमासः, उत्तरपदार्थप्रधानः तत्पुरुषसमासः, उभयपदार्थप्रधानः भवति द्वन्द्वसमासः, अन्यपदार्थप्रधानः भवति ಬಹುಬ್ರೀಹಿಸಮಾಸः। ಸಮಾಸಲಕ್ಷಣಾನಿ ಹೇಗೆ ಅಂದರೆ ಅ ಮುಂದೆ ಅ ಬಂದರೆ ಆ ಆಗುತ್ತೆ ಎನ್ನುವಂಥದ್ದು, ಅದು ಲಕ್ಷಣ. ಅದನ್ನು ಸವರ್ಣದೀರ್ಘ ಸಂಧಿ ಅಂತ ನಾವು ಹೆಸರು ಕೊಟ್ವಿ. ಹಾಗೆ ಪೂರ್ವಪದಾರ್ಥ ಪ್ರಧಾನವಾಗಿದ್ದರೆ ಅದು ಅವಿಭಾವ ಸಮಾಸ ಆಗುತ್ತೆ. ಈ ರೀತಿಯಂಥದ್ದು ಇವು 4 ಸಮಾಸದ ಹೆಸರುಗಳು. ಹಾಗಾದರೆ ಅಲ್ಲಿರುವಂಥದ್ದು ಸಮಾಸದ ಲಕ್ಷಣಗಳು ಅಂತ. ಛಾತ್ರಾಃ ಭವಂತಃ ಏತಾನ್ ಸರ್ವಾನ್ ವಿಷಯಾನ್ ಜ್ಞಾತವಂತಃ ಏವ. ಇದಾನಿಂ ಕಥಂ ಜ್ಞಾಯತೆ ಪರೀಕ್ಷಾಯಾಮ್ ಏಕಂ ಉದಾಹರಣಂ ವಯಂ ದದ್ಮಃ. ರಾಮಪುತ್ರಃ ಇತಿ ಏಕಂ ಉದಾಹರಣಂ ದದ್ಮಃ. तर्हि पूर्वपदार्थप्रधानः वा उत्तरपदार्थप्रधानः वा कथं ज्ञायते? पश्यन्तु छात्राः, एकां परीक्षां कुर्वन्तु, लघुपरीक्षां कुर्वन्तु. गच्छति इति क्रियापदं योजयन्तु, योग्यं क्रियापदं योजयन्तु. अहं गच्छति इति योजितवान् अस्मि. इदानीं पश्यन्तु, रामपुत्रः गच्छति इत्यत्र पुत्रः गच्छति, रामः गच्छति इति वाक्यद्वयं कुर्मः. कः गच्छति? रामः गच्छति वा पुत्रः गच्छति? होग्ता इरोರು ಯಾರು? पुत्रः गच्छति. तर्हि पुत्रः इति पदं कुत्र अस्ति? उत्तरपदमस्ति. रामः न गच्छति, केवलं पुत्रः गच्छति. तर्हि अत्र उत्तरपदार्थप्रधानः भवति. कः समासः? तत्पुरुषसमासः. एवमेव द्वितीयम् उदाहरणं पश्यामः. लवकुशौ इत्यस्ति. कः समासः इति प्रश्नः. तदा एकं योग्यं क्रियापदं योजयामि, गायतः इति. तर्हि लवकुशौ गायतः इत्यत्र कः गायति? लवः गायति वा कुशः गायति? अत्र लवः अपि गायति, कुशः अपि गायति. तदा एव वयं लवकुशौ गायतः इति उपयोगं कुर्मः. अत्र किम् अभवत्? उभयपदार्थप्रधानः अभवत्. उभौ अपि कार्यं कुरुतः. अतः द्वन्द्वसमासः. छात्रः बहु सम्यक्. उपनगरम् इति उदाहरणं स्वीकृतवान् अस्मि. चलति इति योजयामः. कश्चन भिक्षुकः अस्ति, सः उपनगरं चलति. तर्हि भिक्षुकः नगरं न गतवान्, इतोपि नगरस्य समीपे अस्ति. अतः नगरस्य समीपम् इति पूर्वपदस्य अर्थं वयं विशेषरूपेण वदामः खलु. पूर्वपदस्य अर्थस्य प्राधान्यं भवति. अतः एव अत्र कः समासः भवति? पूर्वपदार्थप्रधानः अव्ययीभावसमासः भवति. अग्रे पश्यामः. नीलकण्ठः इति एकम् उदाहरणमस्ति. अत्र पश्यन्तु, नीलकण्ठः आगच्छति इति अहं योजितवान् एकं क्रियापदं. कः आगच्छति? नीलः आगच्छति वा कण्ठः आगच्छति? न, अत्र नीलः अपि न आगच्छति, कण्ठः अपि न आगच्छति. नीलकण्ठः आगच्छति इत्युक्ते शिवः आगच्छति. शिवः नीलकण्ठः अस्ति, अथवा मयूरः आगच्छति इत्यर्थः. तर्हि नीलः इत्यस्य अर्थः शिवः इति वा? कण्ठः इत्यस्य अर्थः शिव इति वा? नैव. अन्यपदार्थप्रधानः भवति अत्र. तर्हि अयं समासः बहुव्रीहिसमासः इति प्रसिद्धः अस्ति. तत्पुरुषमासप्रकारान् दत्तवन्तः. तान् प्रकारान् वयं पश्यामः. प्रप्रथमं प्रियाः छात्राः, तत्पुरुषसमासे प्रधानतया 4 प्रकाराः भवन्ति. यथा भवन्तः जानन्ति, तत्पुरुषसमासः उत्तरपदार्थप्रधानः. सर्वेषु प्रकारेषु उत्तरपदार्थप्रधानः भवति. पश्यामः. प्रप्रथमप्रकारः भवति सामान्यतत्पुरुषसमासः इति. अत्र विभक्त्यनुसारं विग्रहवाक्यं भवति. संस्कृतशिक्षकः इति उदाहरणं, संस्कृतस्य शिक्षकः इति विग्रहवाक्यं. द्वितीयः प्रकारः भवति विशेषतत्पुरुषसमासः इति. अर्थात् कर्मधारयसमासः इति एतस्य नाम. किमर्थम्? अत्र विशिष्टानि पदानि भवन्ति. पश्यन्तु, अत्र एकम् उदाहरणमस्ति. वीररामः इति. वीरः रामः. वीरः इति विशेषणपदमस्ति, अतः विशिष्टं पदम् अत्र अस्ति. कर्मधारयसमासः. द्विगुसमासं वयं पश्यामः तृतीयः प्रकाररूपेण. द्विगुसमासः भवति संख्यापूर्वः भवति. पञ्चवटी इति उदाहरणम्. अत्र पञ्चानां वटानां समाहारः इति विग्रहवाक्यं. तुरीयः प्रकारः अथवा चतुर्थः प्रकारः अस्ति नन् समासः. नकारात्मक अर्थः अत्र भवति. पश्यन्तु छात्राः, उदाहरणम् असत्यम् इति उदाहरणमस्ति.
अत्र न सत्यम् इति विग्रहवाक्यं, समास उदाहरणम् असत्यं न सत्यम् इति विग्रहवाक्यं। प्रियाः छात्राः, इदानीं क्रमशः वयम् एकैकं स्वीकृत्य उदाहरणानि अपि वयं पश्यामः। अर्धदिनम् इति समासः, विग्रहवाक्यं पश्यन्तु, अर्धं दिनस्य, अर्धं दिनस्य। अत्र पश्यन्तु प्रप्रथमपदं विग्रहवाक्ये प्रप्रथमपदं किमस्ति, प्रथमा विभक्तौ अस्ति, अतः प्रथमा तत्पुरुषसमासः। द्वितीयम् उदाहरणम् अर्धफलं, फलस्य अर्धभागं खादति इत्यर्थः, अर्धं फलस्य। पश्यन्तु अत्र विग्रहवाक्यं कथं भवति, अर्धम् इति प्रथमा विभक्त्यन्तम् अस्ति, अर्धं ग्रामस्य, अर्धग्रामः इति भवति, एवमेव अर्धं राज्यस्य, अर्धराज्यं, पुनः पूर्वम् अन्नः, पूर्वाह्नः, एवमेव मध्यम् अन्नः, मध्याह्नः इति भवति, अतः प्रथमा तत्पुरुषमासः इति अत्र नाम दत्तमस्ति। इदानीं पश्यन्तु, धनप्राप्तः, हणवन्न पडेदवनु इत्यर्थः। अत्र कथं विग्रहं वयं कुर्मः, धनं हणवन्नु पडेदवनु, धनं प्राप्तः, धनप्राप्तः। अत्र प्रप्रथमं पदं पश्यन्तु छात्राः, किं भवति, द्वितीया विभक्तिः भवति अत्र, अतः द्वितीया तत्पुरुषसमासस्य प्रकारः भवति अयम्। ज्ञानप्राप्तः, कः अर्थः एतस्य, ज्ञानं प्राप्तः इत्यर्थः, ज्ञानवन्नु पडेदवनु। पुनश्च प्रप्रथमं पदं विग्रहवाक्ये द्वितीया विभक्त्यन्तम् अस्ति। इदानीं वनगतः, वनं गतः, एवमेव दुःखातीतः, कथं भवति, दुःखम् अतीतः, दुःखवन्न मीरिದಂತಹ व्यक्ति ಅಂತರ್ಥ। एवं कूपपतितः, विशेषमस्ति अत्र, कूपं पतितः। सामान्यतः वयं चिन्तयामः ಕೂಪದಲ್ಲಿ ಬಿದ್ದವನು, ಬಾವಿಯಲ್ಲಿ ಬಿದ್ದವನು ಅಂತ ಕನ್ನಡದಲ್ಲಿ ಆ ಥರ ಅರ್ಥ ಬರುತ್ತೆ, ಆದರೆ ಸಂಸ್ಕೃತದಲ್ಲಿ ವಿಶೇಷವಾದಂಥ ಪ್ರಯೋಗ ಆಗಿರೋದ್ರಿಂದ ಅಲ್ಲಿ ಕೂಪಂ ಪತಿತಃ ಇತ್ಯೇವ ಸಾಧು, ದ್ವಿತೀಯ ತತ್ಪುರುಷ ಸಮಾಸಃ ಭವತಿ। ಏವಮೇವ ಕೃಷ್ಣಾಶ್ರಿತಃ, ಪಶ್ಯಂತು, ಕೃಷ್ಣಂ ಆಶ್ರಿತಃ ಇತ್ಯರ್ಥೆ ದ್ವಿತೀಯ ತತ್ಪುರುಷ ಸಮಾಸಃ ಭವತಿ। ಭೂಪ್ರಿಯಃ ಛಾತ್ರಾಃ, ಇದಾनीं ವಯಂ ಪುನರಪಿ ಏಕಂ ಉದಾಹರಣಂ ಸ್ವೀಕುರ್ಮಃ। ಹಸ್ತಲಿಖಿತಂ ಇತಿ ಅಸ್ತಿ, ಅಸ್ಯ ಕಃ ಅರ್ಥಃ, ಹಸ್ತೇನ ಲಿಖಿತಂ, ಕೈಯಿಂದ ಬರೆದಿದ್ದು। ಪಶ್ಯಂತು, ಅತ್ರ ಪ್ರಥಮಪದಂ ಯದಸ್ತಿ ವಿಗ್ರಹವಾಕ್ಯೆ ತತ್ ತೃತೀಯಾ ವಿಭಕ್ತ್ಯಂತಮ್ ಅಸ್ತಿ, ಅತಃ ತೃತೀಯ ತತ್ಪುರುಷ ಸಮಾಸಃ ಭವತಿ। ಏವಮೇವ ಕಾಳಿದಾಸರಚಿತಂ, ಅತ್ರ ಪಶ್ಯಂತು, ಕಾಳಿದಾಸೇನ ರಚಿತಂ, ಕಾಳಿದಾಸೇನ ರಚಿತಂ ವಿಚ್ ಇಸ್ ರಿಟನ್ ಬೈ ಕಾಳಿದಾಸ, ಕಾಳಿದಾಸನಿಂದ ಬರೆದಿದ್ದು, ಅತಃ ಪ್ರಥಮ ಪದಂ ಯದಸ್ತಿ ವಿಗ್ರಹವಾಕ್ಯೆ ತತ್ತು ಕಿಮಸ್ತಿ, ತೃತೀಯ ವಿಭಕ್ತ್ಯಂತಂ। ಏವಮೇವ ನಖಭಿನ್ನಃ, ನಖೈಃ ಭಿನ್ನಃ, ತತ್ಕೃತಂ, ತೇನ ಕೃತಂ, ತತ್ಕೃತಂ, ಪುನಶ್ಚ ಮತ್ಕೃತಂ, ಮಯಾ ಕೃತಂ। ಅತ್ರ ಸರ್ವತ್ರ ವಿಗ್ರಹವಾಕ್ಯೆ ಪ್ರಥಮ ಪದಂ ಯದಸ್ತಿ ಅಥವಾ ಪೂರ್ವಪದಂ ಯದಸ್ತಿ ವಿಗ್ರಹವಾಕ್ಯೆ ತತ್ ತೃತೀಯ ವಿಭಕ್ತ್ಯಂತಂ ಭವತಿ, ಅತಃ ತೃತೀಯ ತತ್ಪುರುಷಮಾಸಃ ಅಸ್ತಿ। ಅಗ್ರೆ ಗಚ್ಚಾಮಃ ಛಾತ್ರಾಃ, ಪಶ್ಯಂತು, ಏಕಂ ಉದಾಹರಣಮಸ್ತಿ, ದೇಶಹಿತಂ। ಕಃ ಅರ್ಥಃ ಅತ್ರ, ದೇಶಾಯ ಹಿತಂ, ಯಾವುದು ದೇಶಕ್ಕೆ ಒಳ್ಳೆಯದೋ ಅದನ್ನು ನಾವು ಮಾಡಬೇಕು, ದೇಶಾಯ ಹಿತಂ, ಅತಃ ದೇಶಾಯ ಇತಿ ಪದಂ ಚತುರ್ಥೀ ವಿಭಕ್ತ್ಯಂತಮಸ್ತಿ, ಅತಃ ಚತುರ್ಥೀ ತತ್ಪುರುಷಮಾಸಃ। ಪುನರೇಕಂ ಉದಾಹರಣಂ, ಕಂಕಣ ಹಿರಣ್ಯಂ, ಕಂಕಣಂ ಬ್ಯಾಂಗಲ್ ಅಂತ ಹೇಳ್ತೀರ, ಬಳೆ ಅಂತ ಹೇಳ್ತೀರ, ಅದಕ್ಕೋಸ್ಕರ ಒಂದಷ್ಟು ಗೋಲ್ಡನ್ನು ಇಟ್ಕೊಂಡಿದ್ದೀವಿ, ಕಂಕಣಾಯ ಹಿರಣ್ಯಂ, ಚತುರ್ಥಿ ವಿಭಕ್ತಿ ಅಸ್ತಿ, ಅತ್ರ ಚತುರ್ಥಿ ತತ್ಪುರುಷಮಾಸಃ। ಪಶ್ಯಂತು, ಗೋಹಿತಂ ಇತ್ಯಸ್ತಿ, ಗವೇಹಿತಂ, ಆರೋಗ್ಯಾರ್ಥಂ, ವಿಗ್ರಹವಾಕ್ಯಂ ಕಥಂ, ಆರೋಗ್ಯಾಯ ಇದಂ, ಯೂಪದಾರು, ಯೂಪಾಯ ದಾರು ಇತಿ। ಏವಮೇವ ಅತ್ರ ಪಶ್ಯಂತು, ಹಾರಕನಕಂ, ಹಾರಾಯ ಕನಕಂ, ಕನಕಂ ನಾಮ ಸುವರ್ಣಂ। ಎಂ ಸರ್ವತ್ರ ವಿಗ್ರಹವಾಕ್ಯೆ ಪ್ರಥಮ ಪದಂ ಚತುರ್ಥಿ ವಿಭಕ್ತ್ಯಂತಂ ಭವತಿ, ಅತಃ ಚತುರ್ಥಿ ತತ್ಪುರುಷ ಸಮಾಸಃ। ಅಗ್ರೆ ಗಚ್ಚಾಮಃ, ಪಂಚಮಿ ತತ್ಪುರುಷಮಾಸಃ ಕಥಂ ಭವತಿ ಇತಿ, ವನಾಗತಃ। ಅತ್ರ ಕಃ ಅರ್ಥಃ ಏತಸ್ಯ ಸಮಾಸಸ್ಯ, ವಿಗ್ರಹವಾಕ್ಯಂ ಕಥಂ ಭವೇತ್, ವನಾತ್ ಆಗತಃ, ಕಶ್ಚನ ವನಾತ್ ಆಗತಃ, ರಾಮಃ ವನಾತ್ ಆಗತಃ ಅಸ್ತಿ, ಅತಃ ಸಹ ವನಾಗತಃ। ಅತ್ರ ವಿಭಾಗಃ ಭವತಿ ಖಲು, ಪೂರ್ವಪದಂ ಯದಸ್ತಿ ತತ್ತು ಪಂಚಮ್ಯಂತಮಸ್ತಿ, ಅತಃ ಪಂಚಮೀ ತತ್ಪುರುಷಮಾಸಃ। ಅಗ್ರೆ ಪಶ್ಯಂತು, ಏಕಂ ಉದಾಹರಣಮಸ್ತಿ, ಸಿಂಹಭಯಂ, ಭೀತಿಃ ಭವತಿ, ಸಿಂಹಾತ್ ಭಯಂ, ಸಿಂಹಭಯಂ,
अत्र सिंहात् इति पञ्चमीभक्त्यन्तं पदम्, अतः पञ्चमी तत्पुरुषसमासः। एवमेव चोरात् भयं चोरभयं, गृहात् आगतः अथवा गृहात् आगता गृहागता, रोगात् भीतिः, अत्रापि पुनः खलात् रक्षितः, खलात् दुष्टजनात् रक्षितः अस्ति, अतः सर्वत्र पञ्चमी तत्पुरुषमासः भवति। अग्रे गच्छामः। षष्ठी तत्पुरुषः समासः भवति शिवपुत्रः इत्यत्र। अत्र प्रथमपदमस्ति विग्रहवाक्ये षष्ठीविभक्त्यन्तम्, अतः षष्ठीतत्पुरुषमासः। वनदेवी इत्यत्र वनस्य देवी भवति। एवमेव वृक्षस्य मूलं वृक्षमूलं, दिनेशः कथं विग्रहवाक्यं, दिनस्य ईशः दिनेशः इति। नदीतीरम् इत्यत्र विग्रहवाक्यं कथं भवेत्, नद्याः तीरं, षष्ठीविभक्त्यन्तं भवेत्। पुनश्च राममन्दिरम् इत्यत्र पश्यन्तु, रामस्य मन्दिरम् इति। एवं सर्वत्र प्रथमपदं यदस्ति विग्रहवाक्ये षष्ठीविभक्त्यन्तम् अस्ति, अतः षष्ठीतत्पुरुषमासः। अग्रे गच्छामः छात्राः। ಭಾಷಣಚತುರಃ कः अर्थः, ಅವನು ಭಾಷಣದಲ್ಲಿ ತುಂಬ ನಿಪುಣ ಅಂತ ಹೇಳ್ತೀವಿ, ಕುಶಲ, ಚತುರ, ಬುದ್ಧಿಮಂತ ಅಂತ ಹೇಳ್ತೀವಿ. ಭಾಷಣೇ ಚತುರಃ, ಭಾಷಣದಲ್ಲಿ ಸಪ್ತಮಿ ವಿಭಕ್ತಿ अस्ति, अतः सप्तमी तत्पुरुषमासः। पुनश्च क्रीडापटुः, पश्यन्तु अत्र क्रीडा इत्यस्ति स्त्रीलिङ्गपदम्, अतः क्रीडायां सप्तमी विभक्तिः, क्रीडायां पटुः। पश्यन्तु प्रथमपदं सप्तमी विभक्त्यन्तमस्ति, अतः सप्तमी तत्पुरुषमासः। एवमेव उदाहरणानि, कार्ये कुशलः कार्यकुशलः, लेखने निपुणः लेखननिपुणः, नृत्ये चतुरा सा नृत्यचतुरा। एवमेव राष्ट्रे भक्तिः भवेत् राष्ट्रभक्तिः। एतानि उदाहरणानि सप्तमी तत्पुरुषमासस्य भवन्ति। सर्वत्र सप्तमी विभक्तिः भवति विग्रहवाक्ये। छात्राः इदानीम् अग्रे गच्छामः। तत्पुरुषमासस्य द्वितीयः प्रकारः अस्ति कर्मधारयः, यत्र विशेषपदानि भवन्ति। पश्यन्तु उदाहरणं वीररामः इत्यत्र। वीरः इति कीदृशं पदम्, अत्र विभक्त्यन्तं कर्तुं वयं न शक्नुमः, वीरस्य रामः इत्यादि कर्तुं न शक्नुमः। वीरः इति एड्जेक्टिव् अथवा विशेषणपदमस्ति, अतः वीरः रामः वीररामः। वीरः इति विशेषणपदं पूर्वपदे अस्ति, अतः विशेषणपूर्वपदकर्मधारयसमासः। नीलमेघः इत्यत्रापि नीलः मेघः नीलमेघः, रक्तकमलम् इत्यत्र रक्तं कमलं रक्तकमलं, पुनश्च कृष्णः सर्पः कृष्णसर्पः, नीलश्च असौ मेघश्च इत्यपि वयं विग्रहवाक्यं कर्तुं शक्नुमः, किन्तु सुलभः मार्गः मया आश्रितः अस्ति। अत्र नीलः मेघः अथवा नीलश्चासौ मेघश्च इत्यपि कर्तुं शक्नुमः। रक्तञ्च तत् कमलं रक्तकमलम् अथवा रक्तं कमलम् इति उभयतापि साधु इति वैयाकरणाः प्रदर्शयन्ति। वयं सुलभमार्गम् अनुसरामः। अग्रे पश्यन्तु। कृताकृतं, कार्यं कृतं वा, कृतं, सम्पूर्णं कृतं, न कृतं। तर्हि कृताकृतं कृतम् अकृतम् इति उभयत्रापि विशेषणपदं भवति, अतः एतादृशः समासः विशेषण उभयपद कर्मधारयसमासः। पश्यन्तु अत्र उभयमपि विशेषणपदमस्ति। शीतोष्णं शीतम् उष्णं शीतोष्णम्। एवमेव शुक्लकृष्णः शुक्लः कृष्णः अपि अस्ति, शुक्लः अपि कृष्णः अपि अस्ति। भुक्ता भुक्तं भुक्तम् अभुक्तम् उभयमपि भवति, अतः अत्र विशेषण उभयपदकर्मधारयसमासस्य एवम् उदाहरणानि एतानि भवन्ति। कुसुमकोमलम् इत्यस्ति। पश्यन्तु अत्र कुसुमम् इव कोमलमस्ति, ಎಷ್ಟು ಸಾಫ್ಟ್ ಆಗಿದೆ ಮೃದುವಾಗಿದೆ ಅಂದರೆ ಹೂವಿನ ತರ ಅಂತ ನಾವು ಹೇಳ್ತೀವಿ. ಪಶ್ಯಂತು ಕುಸುಮಂ ಇವ ಇತಿ ವಯಂ ವದಾಮಃ. ಅತ್ರ ಉಪಮಾನ ಪದಮಸ್ತಿ. ಕುಸುಮಂ ಇತಿ ಉಪಮಾನ ಪದಂ, ಸಿಮಿಲಿ ಇತಿ ಆಂಗ್ಲಭಾಷಾಯಾಂ ವದಂತಿ. ಅಂದರೆ ಹೂವಿನಂತೆ ಅದು ಉಪಮಾನವಾಗಿದೆ, ಅದಕ್ಕೋಸ್ಕರ ಅದನ್ನು ಪೂರ್ವಪದದಲ್ಲಿರೋದ್ರಿಂದ ಉಪಮಾನ ಪೂರ್ವಪದ ಕರ್ಮಧಾರಯ ಸಮಾಸಃ. ಏತಾನಿ ಉದಾಹರಣಾನಿ ಉಪಮಾನ ಪೂರ್ವಪದ ಕರ್ಮಧಾರಯ ಸಮಾಸಸ್ಯ ಭವಂತಿ. अग्रे गच्छामः छात्राः। रामचन्द्रः, रामः कथमस्ति, रामः चन्द्रः इव अस्ति इति अत्र विग्रहवाक्यं। पश्यन्तु तत्र रामः चन्द्रः इव। इदानीम् उपमानपदं कुत्र अस्ति, उत्तरपदमस्ति। चन्द्रः इव उत्तरपदम्, अतः उपमान उत्तरपदकर्मधारयसमासः, उपमानोत्तरपदकर्मधारयसमासः। नरसिंहः द्वितीयम् उदाहरणं। नरः सिंहः इव अस्ति, नरसिंहः। पुरुषऋषभः, पुरुषः ऋषभः इव अस्ति। पुनश्च नरशार्दूलः इत्यत्र नरः शार्दूलः इव अस्ति। एतेषु सर्वेषु उदाहरणेषु उपमानम् उत्तरपदे अस्ति, अतः उपमानोत्तरपदकर्मधारयसमासः भवति।
अस्तु छात्रः इदानीम् अग्रे पश्यामः विद्याधनम् इति एकम् उदाहरणमस्ति। विद्या एव धनम्, अन्यत् धनं नास्ति, विद्या एव धनम्। अत्र कीदृशः प्रकारः भवति इत्युक्ते अवधारणपूर्वपदकर्मधारयसमासस्य उदाहरणं भवति। ज्ञानैश्वर्यं, ज्ञानम् एव ऐश्वर्यम् इति। दुःखाग्निः, दुःखम् एव अग्निः। पुनः मुखचन्द्रः, मुखम् एव चन्द्रः, व्यत्यासः नास्ति मुखचन्द्रयोः मध्ये। अतः एतादृशानि उदाहरणानि अवधारणपूर्वपदकर्मधारयसमासः इति प्रकारस्य भवन्ति। अग्रे पश्यामः संस्कृतभाषाम् अहं वदामि इति वदन्ति। संस्कृतम् इति भाषा इति एतस्य अर्थः। अस्तु अग्रे एतस्य सम्भावनापूर्वपदकर्मधारयसमासः इति प्रकारं वयं वदामः। कैलासपर्वतः, कः अर्थः एतस्य? कैलासः इति पर्वतः। एवमेव गङ्गानदी, गङ्गा इति नदी। आम्रवृक्षः, आम्रः इति वृक्षः। तत्पुरुषसमासस्य प्रकारः अस्ति, तृतीयः प्रकारः अस्ति द्विगुसमासः इति। पश्यन्तु अत्र पञ्चवटी इति एकम् उदाहरणमस्ति। पञ्चानां वटानां समाहारः इति विग्रहवाक्यम्। अत्र पश्यन्तु समासे पूर्वपदं यदस्ति संख्या अस्ति, अतः संख्यापूर्वः द्विगुः इति प्रकारः। एवमेव त्रिभुवनम् इति उदाहरणं, त्रि इति संख्याविशिष्टपदमस्ति, अतः त्रयाणां भुवनानां समाहारः इति विग्रहवाक्यम्। एवमेव द्विगुसमासस्य अन्यानि उदाहरणानि पश्यन्तु। अत्र नवरात्रं तत्पुरुषमासस्य अन्तिमः प्रकारः नन् समासः। पश्यन्तु अत्र नकारात्मकः अर्थः भवति। अत्र अधर्मः इति एकम् उदाहरणं स्वीकृतवान् अस्मि। न धर्मः अधर्मः इति। पश्यन्तु अत्र अ अथवा अन् पूर्वः भवति नन् समासः। अनेकः इति द्वितीयम् उदाहरणम् अहं स्वीकृतवान् अस्मि। अत्र न एकः इति विग्रहवाक्यम्। अत्र ए इति स्वराक्षरमस्ति, अतः अन् इति वयं योजयामः अनेकः इति। एवमेव असत्यम् इत्यत्र न सत्यम् असत्यं। पुनश्च अनुपमा इति उदाहरणे न उपमा अनुपमा। अशक्तः इत्यत्र न शक्तः अशक्तः। एवम् अनसूया इत्यत्र न असूया अनसूया। एतानि उदाहरणानि पश्यन्तु अत्र नन् समासस्य उदाहरणानि भवन्ति। एतेषां प्रश्नानाम् उत्तराणि वदन्तु। पुनश्च छात्राः अग्रेपि पश्यन्तु। समासं कुरुत इत्यत्र न लौकिकम् अलौकिकम् इति अत्र विग्रहवाक्यमस्ति, तद्दृष्ट्वा भवन्तः समासं कुर्वन्तु। दुष्टाः जनाः, समासः कथं भवेत्? दुष्टजनाः इति। त्रयाणां भुवनानां समाहारः त्रिभुवनम् इति। श्वेतवस्त्रम् इत्यस्ति, श्वेतं वस्त्रम् इति विग्रहवाक्यम्। अनावश्यकम् इत्यस्ति, न आवश्यकम् इत्यत्र अनावश्यकम् इति नन् समासः। महाकाव्यं, महत् काव्यं महाकाव्यं। शुभं भूयात्। वदामि संस्कृतं, नमामि भारतं। धन्यवादः प्रियाः छात्राः। शुभं भूयात्।